ओम अथ कीलकस्तोत्रम्। ओम नमश्चण्डिकायै। मार्कण्डेय उवाच। ओम विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयःप्राप्तिनिमित्ताय नमः सोमार्धधारिणे। सर्वमेतद्विजानीयात् मन्त्राणामपि कीलकम् सोऽपि क्षेममवाप्नोति सततं जप्य तत्परः। सिद्ध्यन्त्युच्चाटनादीनि कर्माणि सकलान्यपि एतेन स्तुवतां देवीं स्तोत्रवृन्देन भक्तितः। न मन्त्रो नौषधं तस्य न किञ्चिदपि विद्यते विना जप्येन सिद्ध्येत्तु सर्वमुच्चाटनादिकम्। समग्राण्यपि सेत्स्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम्। स्तोत्रं वै चण्डिकायास्तु तच्च गुह्यं चकारसः समाप्नोति सपुण्येन तां यथावन्निमन्त्रणाम्। सोऽपि क्षेममवाप्नोति सर्वमेव न संशयः कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः। ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितम्। यो निष्कीलां विधायैनां चण्डीं जपति नित्यशः स सिद्धः सगणः सोऽथ गन्धर्वो जायते ध्रुवम्। न चैवा पाटवं तस्य भयं क्वापि न जायते नापमृत्युवशं याति मृते च मोक्षमाप्नुयात्। ज्ञात्वा प्रारभ्य कुर्वीत ह्यकुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पूर्णम् इदं प्रारभ्यते बुधैः। सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जप्यमिदं शुभम्। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत्। ऐश्वर्यं तत्प्रसादेन सौभाग्यारोग्यमेव च शत्रुहानिः परो मोक्षः स्तूयते सा न किञ्जनैः। चण्डिकां हृदयेनापि यः स्मरेत् सततं नरः हृद्यं काममवाप्नोति हृदि देवी सदा वसेत्। अग्रतोमुं महादेव कृतं कीलकवारणं निष्कीलं च तथा कृत्वा पठितव्यं समाहितैः। इति श्री भगवती कीलकस्तोत्रं समाप्तम्।